भगवान विष्णु का यह परम शक्तिशाली मंत्र आपके जीवन में समृद्धि का ऐसा संचार करेगा कि आपको धनवान बनाने के लिए विष्णु जी स्वयं आपके द्वार पर आएंगे भक्तों। क्योंकि प्राचीन आध्यात्मिक मान्यताओं और पुराणों के अनुसार भगवान विष्णु केवल जगत के पालनहार ही नहीं बल्कि समस्त ऐश्वर्य के स्रोत हैं। इसलिए शास्त्रों में उन्हें अमित लक्ष्मीप्रद कहा गया है, जिसका अर्थ है वह शक्ति जो बिना किसी सीमा के असीमित धन और सौभाग्य प्रदान करती है। जब कोई भक्त सच्चे हृदय से इस मंत्र का पाठ करता है या पाठ उच्चारण को श्रवण करता है तो प्रभु उसकी पुकार सुनकर साक्षात रूप में अपनी कृपा बरसाने चले आते हैं, जिससे निर्धनता का अंधकार निमेष मात्र में दूर हो जाता है। आज हम उसी दिव्य विष्णु मंत्र का पाठ करेंगे जो आपके प्रारब्ध की दरिद्रता को उखाड़ फेंकने और आपके कोष को अगाध स्वर्ण राशि से भरने का सामर्थ्य रखता है। भक्तों, यह मंत्र आपके जीवन के सकल ऐश्वर्य द्वारों को स्वयं उन्मुक्त यानी खोल देता है, जिससे वैभव और सुख आपके घर की ओर दिव्य गति से खिंचे चले आते हैं। इस मंत्र के प्रभाव से भगवान पद्मनाभ की करुणा आपके मंदिर और तिजोरी में अविनाशी संपत्ति के रूप में शाश्वत रूप से स्थापित हो जाती है। लेकिन भक्तों, यह बात सदैव अपने हृदय में धारण करें कि भगवान विष्णु उन्हीं के घर में पधारते हैं जहां सत्य का आचरण होता है और धर्म की मर्यादा का पालन किया जाता है। अगर आप भी अपने घर और जीवन में भगवान विष्णु को हमेशा के लिए विराजमान करना चाहते हैं तो इन नियमों का पालन करते हुए 108 दिन तक रोज एक बार इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार श्रवण करें। अभी से सुनना प्रारंभ करें। भगवान विष्णु की कृपा आपको अभी से प्राप्त होने लगेगी। भक्तों, अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय। प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम। प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धिबुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धिबुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धिबुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धिबुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धिबुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी धनराशि संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थिताम सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी धनराशि संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मन्दिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति। प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या। शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु। मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु। मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु। मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु। मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिम मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते। भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णुदेवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेशात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेशात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेशात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेशात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेशात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी शान्ति संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनि में सात सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिंत्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीतांबराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम। प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते भजति लक्ष्मीपतिं सिद्धि बुद्धि प्रदं तम्। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्ट हरतम सुदांतम प्रदिशति बहुवित्तम योनिमेषात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचञ्चलम् आपूरय आपूरय पद्मनाभ करुणा कटाक्षं मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी धनराशि संपत्ति प्रदायकाय स्वाहा। अमित लक्ष्मी प्रदम दिव्य रूपम महांतम विश्व कल्याणदम कष्टहर्तम सुदांतम प्रदिशति बहुवित्तम योनिमेशात् सुभक्ते भजति लक्ष्मीपतिम सिद्धि बुद्धि प्रदम तम। ॐ श्रीं ह्रीं क्लीं विष्णु देवाय मम भवने धन वृष्टिं कुरु कुरु मम प्रारब्धे स्थितां सकल निर्धनताम अचिन्त्य शक्त्या झटति उन्मूलय उन्मूलय नाशय नाशय। पीताम्बराय जगत्पालकाय अगाध स्वर्ण राशिं मम कोशे अचंचलम आपूरय आपूरय। पद्मनाभ करुणा कटाक्षम मम मंदिरे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी संपत्ति प्रदायकाय स्वाहा। यदि आप चाहते हैं कि भगवान विष्णु की कृपा से आपके घर में धन वृष्टि हो और आप हमेशा के लिए धनवान बने, तो अपने मन में परोपकार और कर्म में ईमानदारी रखें और रोज इस मंत्र पाठ को एक बार पूरा सुनें। वीडियो को लाइक शेयर करें और यदि आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब कर दरबार की घंटी जरूर बजाएं। धैर्य रखें, जगत के स्वामी का आशीर्वाद आप पर सदैव बनी रहेगी भक्तों।